ओम नमो हिरण्यवाहवेशनान्यदिशञ्च पतये नमो नमो वृक्षेभ्य हरिकेशेभ्य पशूनां पतये नमः नमो वृक्षेभ्य हरिकेशेभ्य पशूनां पतये नमः नमः सस्पिञ्जराय दिशिमते पतीनां पतये नमो नमो हरिकेशाय पविदिने पुष्टानां पतये नमः नमो बभ्रुषाय व्याधिजन्नानां पतये नमो नमो भवस्य यदि जगतां पतये नमः नमो रुद्राय तताय नक्षत्राणां पतये नमो नमः सुताय हन्ते वनानां पतये नमः नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भूपन्तये वारिवस्कृतौषधीनां पतये नमः नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो चेर्घोषाय क्रन्दयते पतीनां पतये नमः नमो कृष्णाय ताय धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिनाव्याधिनीनां पतये नमः नमः कक्कुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमः नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमः निषङ्गिणेषु धीमते तस्कराणां पतये नमः नमः शुकायुभ्यजिघागुसभ्योमुष्णतां पतये नमो नमः सीमद्भ्यो नक्तृभ्यो नमः नमः ईशुकृभ्यो नतस्कराणां पतये नमः नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निषङ्गिणेषु धीमते तस्कराणां पतये नमः नमः शुकायुभ्यजिघागुसभ्योमुष्णतां पतये नमो नमो सीमद्भ्यो नक्तञ्चलतिभ्यो विकृन्तानां पतये नमः नमो उष्णीष्णे गिरिचराय कुलुञ्चानां पतये नमो नमो इषुमद्भ्यो धन्वैभ्यो सबो नमः नमो आकन्यनेभ्यो प्रतिदधानेभ्यो सबो नमो नमः आयच्छद्भ्यः सबो नमः नमो विश्रुद्भ्य विद्यद्भ्य सबो नमो नमः स्वपद्भ्य जाग्रद्भ्य सबो नमः नमः शयानेभ्यासिनेभ्य सबो नमो नमः तिष्ठद्भ्य धावद्भ्य सबो नमः नमः सभाभ्य सभापतिभ्य सबो नमो नमः स्वेभ्य स्वपतिभ्य सबो नमः नमाभ्यादिभ्यो विविध्यन्तिभ्य सबो नमो नमो गणाभ्य ध्रुवतिभ्य सबो नमः नमो गणेभ्यो गणपतिभ्य सबो नमो नमो व्रातेभ्य व्रातपतिभ्य सबो नमः नमो वृश्चेभ्यो वृश्चपतिभ्य सबो नमो नमो विरूपेभ्यो विश्वरूपेभ्य सबो नमः नमः सेनाभ्य सेनानीभ्य सबो नमो नमो रथेभ्य रथेभ्य सबो नमः नमः क्षत्रुभ्य संग्रहितृभ्य सबो नमो नमः नमो सख्यभ्यो रथक नमः सेनाभ्य सेनानीभ्य सबो नमो नमो रथेभ्य रथेभ्य सबो नमः नमः क्षत्रुभ्य संग्रहितृभ्य सबो नमो नमः महद्भ्य अर्भकेभ्य सबो नमः नमः सख्यभ्यो रथकारेभ्य सबो नमो नमः कुलालेभ्य कर्मारेभ्य सबो नमः नमो निषादेभ्यः पुंजिष्ठेभ्य सबो नमो नमः शुनिभ्यो मृगेभ्य सबो नमः नमः सख्यभ्यो रथकारेभ्य सबो नमो नमः कुलालेभ्य कर्मारेभ्य सबो नमः नमो निषादेभ्य पुंजिष्ठेभ्य सबो नमो नमः शुनिभ्यो मृगेभ्य सबो नमः नमः स्वभ्य स्वपतिभ्य सबो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राख्याय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो विधुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च सवृद्धे च नमो ग्र्याय च प्रथमाय च नमः शवे च चिराय च नमः शीघ्र्याय च शिभ्याय च नमो ऊर्म्याय च वसन्याय च नमो नादेयाय च दिव्याय च नमो शवे च चिराय च नमः शीघ्र्याय च शिभ्याय च नमो ऊर्म्याय च वसन्याय च नादेयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमो पूर्वजाय च परजाय च नमो मध्यमाय च पगलभाय च नमो जगन्याय च बुधन्याय च नमः शोभ्याय च प्रसर्याय च नमो जाम्याय च खेम्याय च नमः श्लोक्याय च प्रसन्याय च नमो रूपज्याय च खल्याय च नमो वन्याय च कक्ष्याय च नमो श्रवाय च प्रतिश्रवाय च नमः आशुषणाय च सुराय चापविजसुराय चापवेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरुदिने च नमो सुताय च सुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निषङ्गिने च श्रुतिमदे च नमो तिक्ने च विचायुधिने च नमो स्वायुधाय च सुधन्वने च नमो श्रुत्याय च पथ्याय नमो काट्याय च नित्याय च नमो कुल्याय च सरस्याय च नादेयाय च वैजन्ताय च नमो गुप्याय च भट्याय च नमो च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ष्याय च वर्ष्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमो सोमाय च रुद्राय च नाम्राय च अरुणाय च
नमः संगवे च पशुपतये च नमो उग्राय च भीमाय च नमो उग्रेवधाय च दुर्योधनाय च नमो मन्त्रे च हनियसे च नमो वृक्षेभ्यो ऋकेशेभ्यो नमस्ताराय नमः सम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवस्वराय च नमः पार्ज्याय च वार्ज्याय च नमः पुत्रणाय च नमः तीर्थ्याय च कुल्याय च नमः षष्प्याय च फेन्याय च नमः शिखत्याय च प्रवाह्याय च नमः किकुंशिलाय च खेणाय च नमः कपर्दिने च पुलस्तिने च नमः ईरिण्याय च प्रवध्याय च नमो व्रज्याय च गोष्ठ्याय च तल्प्याय च गेह्याय च नमो हृद्याय च निवेश्याय च नमः काट्याय च गोरेष्ठाय च नमः शुष्क्याय च हरित्याय च नमः पादुंसव्याय च रजस्याय च नमो लोप्याय च लोप्याय च नमो उद्व्याय च सुरभ्याय च नमो पर्णाय च पर्णसदाय च नमो उद्गोरमाणाय च विघ्नते च नमः आखिद्यते च प्रकिद्यते नमः ईशुकृद्भ्य नमस्कृत्य सबो नमो वकिर्केभ्यो देवानागुरुदेभ्यो नमो विचिनकेभ्यो विकिरणकेभ्यो नमः आनयतेभ्यः द्राप्यन्धसस्पद्धरिद्रनीललोहितासां प्रजानमेषां पशूनां मोर्मर्मुचन किञ्चनाममुद निमा रुद्राय तपसे कपर्दिने खेदविराहे प्रवरामहे मति यथा समसद्दीपदे चतुष्पदे विश्वं पुष्टं ग्राम्यस्मिन्नातुरं जाते रुद्रशिवा तनु शिवा विश्वभेषजी शिवा ऋतस्य भेषजी तयानो म्लजीवसे परिणो हेति रुद्रस्य पूज्यत्वप्तेश्व दुर्मति महीगात् अवस्थिरामगवदस्तनसमिध्वस्तकाय तनयाय मृड मिढुष्टम शिवत्तम शिवो न सुमना भव परमे वृक्षायुधं निधाय कृतिं वसानाचर पिनाकं बिभ्रता वहि विकिरुद्रविलोहित नमस्ते अस्तु भगवजास्ते सहस्रमहतन्नमस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बाहोत्तव हेतयः तासामितान् भगव प्राचीनं खाकृति असंख्यात सहस्राणि जे रुद्रादिमम्यां तेषां सहस्रजने बद्धन्वानि तन्मजे ओम अस्मिन् महत्यन्नव्यन्तरिक्षे भवाधि तेषां सहस्रयोजने वधन्वानि तन्मजे नीलग्रीवासिति कण्ठा देवगुरुद्रा उपस्थिताः तेषां सहस्रयोजनवधन्वानि तन्मजे नीलग्रीवासिति कण्ठा सर्वाधक्षमाचराः तेषां सहस्रयोजने वधन्वानि तन्मजे नीलग्रीवासिति कण्ठा देवगुरुद्रा उपस्थिताः तेषां सहस्रयोजनवधन्वानि तन्मजे नीलग्रीवासिति कण्ठा सर्वाधक्षमाचराः तेषां सहस्रयोजनवधन्वानि तन्मजे ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिता तेषां सहस्रयोजनवधन्वानि तन्मजे ये हुतानामधिपतयो विशिखासकपर्दिना तेषां सहस्रयोजनवधन्वानि तन्मजे ये पथां पतिरक्षिण इळवृदायुर्जुध तेषां सहस्रयोजनवधन्वानि तन्मजे ये तीर्थानि प्रचरन्ति शुकाहस्तानि संगिण तेषां सहस्रयोजनवधन्वानि तन्मजे ये वृक्षजन्येषु विद्यन्ति पात्रेषु पीबतो जनान् तेषां सहस्रयोजनवधन्वानि तन्मजे जयतापन्तश्च भूयागुंसश्चो दिशो रुद्रावितस्थिरे तेषां सहस्रयोजनवधन्वानि तन्मजे नमोऽस्तु रुद्रेभ्यो जे दिविजेषां वर्षमेषव तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतिचि दशोदिचि दशोद्भाः तेभ्यो नमोऽस्तु तेनो वन्तु तेनो मृडयन्तु तेनो जन्दिष्णो जस्नो दृष्टि तमेषां जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्षे जेषां वातैषवः तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतिचि दशोदिचि दशोद्भाः तेभ्यो नमोऽस्तु तेनो वन्तु तेनो मृडयन्तु तेनो जन्दिष्णो जस्नो दृष्टि तमेषां जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेषामन्नमेषवः तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतिचि दशोदिचि दशोद्भाः तेभ्यो नमोऽस्तु तेनो वन्तु तेनो मृडयन्तु तेनो जन्दिष्णु जस्नो दृष्टि तमेषां जम्भे दद्मः ओम नमस्ते रुद्रमन्यवौतो तैषवय नमः बाहुभ्यं तते नमः जाते रुद्रशिवातनु रघोरपपकाशिनि तयानस्तुन्दसन्तमया गिरिशन्तविचाकशिः जामिषुं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरिधृतां कुरु माहिंसि पुरुषं जगत् शिवे नमसत्त्वा गिरिशाच्छा वदामसि यथा न सर्वमि जगद् असद अध्यवोचदधिवक्ता प्रथमो दैव्यभीषक अहीगुं च सर्वान् जम्भयन् सर्वासु जातु धन्यधरा चिपराशुभ असौ यस्ताम्रवर्णौ तव भ्रूसुमङ्गलः ये चैनकं रुद्राभितोदीक्षश्रिताः सहस्रशो वैखाग्ं हेळयीमहे असौ यवसर्वती नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्दहार्च सदृष्टुमृयातिनः नमोऽस्तु नीलग्रीवाय सहस्राख्याय मिढूषे अतोजस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धनुनस्तमोभयोरत्योर्जां जाश्चते हस्तैषव परात भगवो भव विजयं धनु कपर्दिनो विशल्यो बाणवानुत अनेशन्नस्य जायशवाबुरस्य निसंहति
परीते धन्वनो हेतिरस्मान्मुनक्तु विश्वतः अतो जयसुधीस्तवार्यस्मन्निधेयितं जाते हेतिमिढोष्टम हस्ते बभुवते धनो तयास्मन् विश्वतस्तमया परिभुज अवतत्य धनुष्ट्वगुं सहस्राख्यसते सुधे निषिर्य शल्यानां मुखाशिवो न सुमना भव नमस्तायुधाय नाथताय धृष्णवे उभाभ्यां तदे नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानवर्भकं मानोख्यन्तमुतमानोत्थितं मानो वधेपितरं मुतमात्रं मानो प्रियास्तं रुद्ररीरिषः मानस्तोकेतनय मान आयुषी मानो गोसुमान अश्वेश्वरीरिषः मानो विरानुद्रभामिनो वधि अविस्मन्तः सतमित्वा हवामहे। ओम एष ते निरुते भागस्त्वं जुषस्व स्वाहा अग्निनेत्रेभ्यो देवेभ्यो पुरसभ्यः स्वाहा जमनेत्रेभ्यो देवेभ्यो दक्षिणसभ्यः स्वाहा विश्वदेवनेत्रेभ्यो देवेभ्यो पश्चात्सभ्यः स्वाहा मित्रावरुणनेत्रेभ्यो वा मरुनेत्रेभ्यो वा देवेभ्यो उत्तरसभ्यः स्वाहा सोमनेत्रेभ्यो देवेभ्यो उपरिसभ्यो दिवसभ्यः स्वाहा जे देवा अग्निनेत्राः पुरस्तभ्यः स्वाहा जे देवा जमनेत्रा दक्षिणसस्तेभ्यः स्वाहा जे देवा विश्वदेवनेत्राः पश्चात्सस्तेभ्यः स्वाहा जे देवा मित्रा वरुणनेत्रा वा मरुनेत्रा उत्तरसस्तेभ्यः स्वाहा जे देवा सोमनेत्रा उपरिषदुवसन्तस्तेभ्यः स्वाहा नमस्ते हरसे शोचिषे नमस्ते अस्तर्चिषे अन्याकृत्य अस्मन्तपन्तु हेतय पापकोऽस्मभ्यगं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्रवे नमस्ते भगवन्नस्तु जतस्वः समीहसे न तं विदात च इमा जजानन्यजुष्माकमन्त्रं बभूव निहारेण प्रावृता जल्प्यजासु तृप्तसहस्रन्ति विश्वकर्मा ह्यजनिष्ठा देवादिगन्धर्वो अभवद्वितीय तृतीय पिता जनितो स्वधीन पमां गर्भं व्यदत पुत्रा वयं सोमव्रते तव मनस्तनुसुभ्रतः प्रजावन्तश्चेमहि एष ते रुद्रभागसहस्रं विकयातुं जुषस्व स्वाहा एष ते रुद्रभागाकुस्ते पशुः नवरुद्रमधिमह्यवदेवं त्र्यम्बकं जथानुवस्य शस्त्र तथानु श्रेयशस्त्र तथानु व्यवसायत भेखजमसि भेखजं गविश्वाय पुरुषाय भेखजं सुखं मेघाय मेघे ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुख्यमामृतत् ॐ त्र्यम्बकं जजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनादितो मुख्यमामतः एतेन रुद्रावशेन परो मुजवतोतिः अवतत धन्वपिनाकवशकृतिवास अहिगं शिवसन्तोतिः बाजीनां वाचुवतो भक्ष्यस्मनेतसिक्तं मृतं मलाय विश्वेदेवाव्यस्तं प्रजया धनेन बाज्यं वाजिनस्योपहूतस्य भक्ष्यामि बाजे बाजे भूयासं सवित्रावृष्टा दैव्यापौन्दन्तु वेतनं दीर्घाय त्वय वर्चसे विधोष्टम शिवोत्तम शिवो न सुमना भव परमे वृक्षाय धन्निधाय कृतिं वसानाचरपिनाकं विप्रदागहि विगिरुद्रविलोहित नमस्ते अस्तु भगव जास्ते सहस्रमहतन्नमस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बाहुत्तवयेतय तासा निजान भगव पराचीनमुखाकृति असंख्याता सहस्राणि ये रुद्रादिभूम्यां तेषागुं सहस्रभुजनवधन्वानि तन्मसि ॐ सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात स भूमिं सर्वतः स्मृत्वा तिष्ठत साङ्गुलं पुरुषैवेदं सर्वं यद्भूतं यच्च भाव्यं उतामृततो शेषानो जदन्येनातिरोहति एतावानस्य महिमा तुज्यायंस पुरुषः पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादुद्धौदित्पुरुषः पादस्येहामवत् पुनः ततो विश्वं व्यक्रामश्चासननशने अभि ततो विराडजायत विराजो अधिपुरुषः स जातोऽतिरेचितपश्चात् भूमिमथो पुरः तस्माद्यज्ञाश्च बहुत संवृतं पृषदाज्यं पशुतां चक्रिवायुव्यानारण्यं रम्याश्च तस्माद्यज्ञाश्च बहुत रुचस्सामानि जज्ञिरे छन्दागंसि जगिरे तस्मादजायत तस्मादस्वाजायन्त जे किचोभयादत गावो जगिरे तस्माजाता जावयः तं यज्ञं वैप्रोख्यं पुरुषं जातमग्रतः तेन देवा यजन्त साध्या ऋषयश्च यदपुरुषं यदधूः कतिधाप्य कल्पयन्
मुखं किमशत किं वा किं रूपाद उच्यते ब्राह्मणस्य मुखमासिदबाहुराजन्यो कुरुतः उरुतजस्य चदवैश्य पद्भ्यागं सुद्रोजायत चन्द्रमा मनसो जातो चक्षुः सूर्यो जायत छत्रादवायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासिदन्तरिक्षं शिश्नोत समवर्तत पद्भ्यां भूमिदिशसूत्रान् तथा लोकाकल्पयन् जतपुरुषेण हविषा देवयज्ञमतन्वद वसन्तोऽस्यासिदज्यं ग्रीष्मैद्म शरद्धवि सप्तास्यासन्नपरिधय स्त्रीः सप्तसमिधा कृता देवा यदिगतन्वान् भद्रं पुरुषं पशुं यज्ञेन यज्ञं यजन्त देवाः स्तानि धर्माणि प्रथमानि आसन्नः ते होनाकं महिमान् सचन्त यत्र पूर्वे सद्याः सन्ति देवाः ॐ स्वस्ति नो इन्द्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योऽरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पयोखदिषु पयो दिव्यन्तरिक्षे पयोधाः पयस्पतिः पयः पृथिव्यां पयोखदिषु पयो दिव्यन्तरिक्षे पयोधाः पयस्पतिः ॐ अग्निदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवते इन्द्रो देवता वरुणो देवता ॐ सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमो कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो थघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशान सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ द्यौः शान्ति अन्तरिक्षगुं शान्तिः पृथिवी शान्ति आपः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्मं शान्तिः सर्वगुं शान्ति शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ शान्ति शान्ति शान्तिः सुशान्तिर्भवतु सर्वारिष्टशान्ति भवतु कालहर दुःखहर कण्टकहर हर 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 महादेव पार्वतीपतये नमः। ॐ विश्वेश्वराय नरकार्णवतारणाय कर्णामृताय शशिशेखरधारणाय कर्पूरकान्तिधवलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकलाधराय कालान्तकाय भुजगाधिपकङ्कणाय गंगाधराय गजराज विमर्दनाय दारिद्र्यदुःखदहनाय नमः शिवाय चरमाम्बराय शवभस्मविलेपनाय भालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादजुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराज विभूषणाय हेमांशुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय तमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरतारणाय कालान्तकाय कमलासनपूजिताय नेत्रत्रयाय शुभलक्षणलक्षिताय
दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नाट्यप्रियाय नगराजसुताप्रियाय पुण्येषु पुण्यभरिताय सुरार्चिताय दारिद्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय फलदाय गणेश्वराय गीतप्रियाय वृषभेश्वर वाहनाय मातङ्गचर्मवसनाय महेश्वराय दारिद्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन कृतं स्तोत्रं सर्वरोगनिवारणं सर्वसम्पदकरं शीघ्रं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं जपठे नित्यं स हि स्वर्गमवाप्नुयात्। ॐ नना सुगन्धपुष्पाणि यथाकालोद्भवानि च पुष्पाञ्जलिमया दत्तं गृहाणं परमेश्वर नमः शिवाय श्रीपञ्चलिङ्गेश्वराय नमः। मन्त्रपुष्पाञ्जलिं समर्पयामि।